नमः सर्वेभ्यः। अद्य दशगणी प्रक्रियायां त्रयोदशः पाठः। लोट्लकारे अङ्गकार्यं कथं भवति इति अस्माभिः अधीयमानमस्ति। तत्र नवमगणे, द्वितीयगणे एवं सप्तमगणे कथं भवति इति अद्य पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तत्र आदौ अदन्तम् अङ्गं भवति। लोट्लकारस्य प्रत्ययनिर्माणं सम्यगेव अधीतम्। तत्र परस्मैपदे लोटो लङ्वत् इति लङ्लकारवत् अतिदेशः भवति, येन तस्थस्थमिपां तां तं तामः इत्यनेन तां तं त इति आदेशाः वस्मसोः सकारस्य नित्यं यतः इत्यनेन लोपः स्व म। एरुः इत्यनेन इकारस्य उकारः, ति इत्यस्य तु, अन्ति इत्यस्य अन्तु, सेर्ह्यपिच इत्यनेन सि प्रत्ययस्य हि इति आदेशः तस्य अङ्गम् अदन्तमस्ति चेत् अतोहेः इत्यनेन लुक् भवति। तु हि इत्येतयोः स्थाने आशीर्लोट्, आशीरर्थे यत्र लोट्लकारः तत्र तुह्योस्तातङ् आशिष्यन्यतरस्याम् इति सूत्रेण तातङ् आदेशः भवति विकल्पेन। ततः आडुत्तमस्य पिच्च इत्यनेन उत्तमपुरुषे आट् आगमः भवति। मेर्निः इति मिपः स्थाने नि आदेशः। एवम् आत्मनेपदप्रत्ययान् पश्यामः चेत् तत्र सर्वत्र टित आत्मनेपदानां टेरे इति एत्वं भवति। आम् एतः इत्यनेन एकारस्य आम् आदेशः, सो ताम् इताम् अन्ताम् इथाम् इति चतुर्षु भवति। से थाससे इति से ध्वे एतयोः समाभ्यां वामौ इत्यनेन व अम् आदेशः। उत्तमपुरुषे एत ऐ इति ऐकारः, आडुत्तमस्य पिच्च इति आडागमश्च भवति। अङ्गम् अदन्तमस्ति चेत् मध्ये केवलं सन्धिः भवति। तत्र ह्रस्वाकारः अस्ति चेत् अतोगुणे इत्यनेन पररूपं भवति। इकारः अस्ति चेत् आद्गुणः इत्यनेन गुणसन्धिः। आटि कृते आडागमः यत्र अस्ति तत्र अकस्सवर्णे दीर्घः इति सवर्णदीर्घः। ऐ प्रत्यये वृद्धिरेचि इत्यनेन वृद्धिसन्धिः। एवं सन्धिकार्यमेव भवति, अङ्गकार्यं किमपि न भवति। अङ्गम् अभ्यस्तं तृतीयगणे यत्र अस्ति तत्र जुहु बिभि इति अङ्गं पित्सु प्रत्ययेषु। एतत् स्मर्तव्यं, लोट्लकारे सर्वे उत्तमपुरुषप्रत्ययाः पित् प्रत्ययाः। आडुत्तमस्य पिच्च इत्यनेन पित्त्वं तेषां विधीयते। पित्सु प्रत्ययेषु गुणः भवति, जुहोतु बिभेतु जुहवानि बिभयानि इत्यादि। अपित्सु अजादिप्रत्यये परे बिभि इत्यस्य एरनेकाचो संयोगपूर्वस्य इत्यनेन जुहु इत्यस्य हुष्णुवो सार्वधातुके इति यण् भवति। तत्र हलादि अपित् प्रत्यये परे भियोऽन्यतरस्याम् इत्यनेन विकल्पेन ह्रस्व इकारः भवति। पञ्चम अष्टमगणयोः प्रक्रिया प्रायेण समानरीत्या भवति। अत्रापि पित्सु प्रत्ययेषु गुणः शक्यते चेत् अवादेशः भवति। अपित्सु प्रत्ययेषु हुष्णुवो सार्वधातुके इत्यनेन यण् भवति। अपित्सु हलादिप्रत्ययेषु न किञ्चित् भवति। अत्र हि इत्यस्य उतश्च प्रत्ययात् असंयोगपूर्वात् इत्यनेन लोपः। समानं भवति अष्टमगणे, तत्र इको एणचि इत्यनेन यण् भवति, न तु हुष्णुवोः इत्यनेन इति एकः एव भेदः, अन्यत् सर्वं समानम्। इदानीं नवमगणः, गायत्री भगिनी वा? पुत्री द्रव्य विनिमये क्रियापदि अनिट् क्रीणा इति अङ्गं सिद्ध्यति।
क्रीणाति प्रथमपुरुषे एकवचने क्रीणाति प्रत्ययः एरुः इति अनेन इकारस्य स्थाने उकारादेशः भवति क्रीणातु इति रूपं सिद्ध्यति तुह्योः तातम् आशिष्य अन्यतरस्याम् इति सूत्रेण विकल्पेन तातम् आदेशः भवति अतः रूपद्वयं भवति क्रीणातु क्रीणातात् क्रीणातात् न तातङ् इति ङित् किं भवति तत्र रूपं किम् तात् भवति अन्यदेकं कार्यं भवति ईवल्यगोः न प्रत्ययान्तानाम् आकारस्य ईकार आदेशः फलादौ इति अथवा क्रीणीतात् इति क्रीणीतात् सम्यक् क्रीणातु क्रीणीतात् अन्ते अट्टु वाङ्लुं व्यवायेपि इति नत्वं भवति क्रीणातु क्रीणीतात् द्विवचने तस् प्रत्ययः तस् समीपां तां तं कामः इति तस् स्थाने ताम् आदेशः भवति क्रीणाताम् इति रूपं भवति अनन्तरम् ईहल्यगोः इति सूत्रेण ईकारादेशः भवति आकारस्य स्थाने क्रीणीताम् इति रूपं सिद्ध्यते अन्ते अट्टु वाङ्लुं व्यवाये अपि इति नत्वं भवति क्रीणीताम् इति अन्तिमरूपं भवति बहुवचने क्रीणन्तु क्रीणा जी प्रत्ययः जोन्तः इति प्रत्ययजकारस्य अन्तादेशः क्रीणा अन्ति इति रूपं सिद्ध्यति अनन्तरम् एरुः इति इकारस्य स्थाने उकारः आदेशः भवति क्रीणा अन्तु समाभ्यस्तयोरातः इति श्नाप्रत्ययान्तानाम् आकारस्य लोपः अजातौ इति क्रीण् अन्तु इति भवति अट्टु वाङ्लुं व्यवाये अपि इति मत्वं भवति क्रीणन्तु इति अन्तिमः मध्यमपुरुषे एकवचने सिट् प्रत्ययः क्रीणासि सेह्यपि च इति सी प्रत्ययस्य स्थाने हि आदेशः भवति क्रीणाहि स च अपि प्रत्ययः तुह्योः तातम् आशिष्य अन्यतरस्याम् इति विकल्पेन तातम् आदेशः भवति रूपद्वयं सिद्ध्यति क्रीणाहि क्रीणीतात् ईवल्यगोः इति आकारस्य ईकारादेशः क्रीणीतात् अन्तिमे इत्यत्रापि भवति भगिनि यतोहि अपित् अतः तत्रापि ईहल्यघोः इत्यनेन ईत्वं भवति क्रीणीः क्रीणीतात् क्रीणीतात् अन्ते अट्टु वाङ्लुं व्यवाये अपि इति नत्वं भवति क्रीणीः क्रीणीतात् इति रूपं भवति द्विवचने थस् प्रत्ययः तस्थस्थमिकां तां तं तामः इति थस् प्रत्ययस्य तम् आदेशः भवति क्रीणा तम् ईहल्यगोः इति आकारस्य स्थाने ईकारादेशः हलादौ इति क्रीणीताम् भवति अट्टु वाङ्लुं व्यवाये अपि इति नत्वं भवति क्रीणीतम् इति अन्तिमरूपं सिद्ध्यति बहुवचने थ प्रत्ययः क्रीणा थ तस्थस्थमिकां तां तं तामः इति थ स्थाने थ आदेशः भवति क्रीणा थ ईहल्यगोः इति आकारस्य स्थाने ईकारादेशः क्रीणीत अट्टु वाङ्लुं व्यवाये अपि इति क्रीणीत नत्वं भवति उत्तमपुरुषे मित् प्रत्ययः मेर्निः इति मित् प्रत्ययस्य नि आदेशः भवति क्रीणा नि आडुत्तमस्य पिच्च इति आड् आगमः भवति क्रीणा आनि श्नाभ्यस्तयोरातः इति श्नाप्रत्ययान्तानाम् आकारस्य लोपः
क्रीम् आनि क्रीणानि अत्र लोपः न भवति। कथं लोपः? लोपः निति प्रत्यये एव। अयं पित् प्रत्ययः। अपित्सु प्रत्ययेषु एव लोपः। अत्र क्रीणा आनि अकस्सवर्णे दीर्घः क्रीणानि। अत एव विशिष्य सार्वधातुकलकारेषु सर्वत्र पित् अपित् तत्र सः भेदः सर्वत्र अस्ति. सो दे आर् नेवर् द सेम्, रैट्? वेरि वेरि रेर्लि. सो सूत्रार्थ अवगमने अपि कुत्र भवति तत् सूत्रस्य प्रवृत्तिः तस्य सूत्रस्य इति ज्ञातव्यं. प्रत्ययं यदा पश्यामः झटिति सः पित्वा अपित्वा इति मनसि भवेत्. क्रीणा आनि अकस्सवर्णे दीर्घः क्रीणानि. मध्यमपुरुषे वस् प्रत्ययः क्रीणा वस् नित्यं नितः इति नित्सु लकारेषु उत्तमपुरुषप्रत्ययस्य सकारलोपः क्रीणा व आडुत्तमस्य पुच्च इति आट् आगमः क्रीणा आव अत्रापि अकस्सवर्णे दीर्घः इति क्रीणाव अन्ते क्रीणाम क्रीणामपि समानम्. अग्रे आत्मनेपदे क्रीणीतां क्रीणा त प्रत्ययः क्रीणा त पित आत्मनेपदानां तेरे इति ति संज्ञकस्य एकारादेशः क्रीणा ते आम् एतः इति एकारस्य आम् आदेशः क्रीणाताम् ई हल्यगोः इति आकारस्य ईकारादेशः हलादौ इति क्रीणीताम् अन्ते लत्वम् अन्तुपाणि क्रीणीताम् इति अन्तिमरूपम् द्विवचने आतां प्रत्ययः क्रीणा आतां पित आत्मनेपदानां तेरे इति क्रीणा आते आम् एतः इति एकारस्य आम् आदेशः क्रीणा आताम् श्नाभ्यस्तयोरातः इति आकारस्य लोपः अजादौ इति क्रीन् आताम् अन्ते लत्वे भवति मध्यं भवति क्रीणाताम् इति अन्तिमरूपम् बहुवचने झ प्रत्ययः क्रीणा झ क्रीणा अत् आत्मनेपदेषु अणतः इति अणदन्तात् अङ्गात् परस्य झकारस्य आदेशः पित आत्मनेपदानां तेरे इति क्रीणा अते आम् एतः इति एकारस्य आम् आदेशः क्रीणा अताम् श्नाभ्यस्तयोरातः इति श्नाप्रत्ययान्तानाकारस्य लोपः क्रीन् अताम् अट्टुपान्नं व्यवायेपि इति नत्वं क्रीणताम् मध्यमपुरुषे एकवचने थास् प्रत्ययः थासस्य इति थास् प्रत्ययस्य से आदेशः क्रीणा से तवाभ्यां वामौ इति वकारस्य स्थाने एकारस्य स्थाने व आदेशः क्रीणा स्व ई हल्यगोः इति आकारस्य ईकारादेशः क्रीणी स्व आदेशप्रत्ययोः इति षकारः क्रीणीष्व अट्टुपान्नं व्यवायेपि इति नत्वं क्रीणीष्व द्विवचने आथां प्रत्ययः क्रीणा आथां पित आत्मनेपदानां तेरे इति क्रीणा आथे आम् एतः इति एकारस्य आम् आदेशः क्रीणा आथाम् श्नाभ्यस्तयोरातः इति श्नाप्रत्ययान्तानाम् आकारस्य लोपः क्रीम् आथाम् अट्टुपान्नं व्यवायेपि इति नत्वं क्रीणाथाम् क्रीणीध्वं ध्वं प्रत्ययः क्रीणा ध्वं पित आत्मनेपदानां तेरे इति एकारादेशः क्रीणा द्वे आम् एतः इति एकारस्य आम् आदेशः क्रीणी ध्वम् ई हल्यगोः इति आकारस्य ईकारादेशः क्रीणी ध्वम् अट्टुपान्नं व्यवायेपि इति नत्वं क्रीणी ध्वम् उत्तमपुरुषे क्रीणै इत् प्रत्ययः
हलन्त्यं तस्य लोपः इति इ इति अवशिष्यते। क्रीणा इ पिट आत्मनेपदानां टेरे इति क्रीणा ए एत ऐ इति उत्तमपुरुषप्रत्ययानाम् एकारस्य ऐकारादेशः क्रीणा ऐ। आडुत्तमस्य पिच्च इति क्रीणा आ ऐ। आटश्च इति क्रीणा ऐ। वृद्धिरेचि इति सूत्रेण क्रीणै। अट्टुप्वाङ्गं विवाये अपि इति नत्वं क्रीणै। क्रीणा वहै वहि प्रत्ययः क्रीणा वहि पितात्मनेपदानां टेरे इति क्रीणा वहे एत ऐ इति एकारस्य ऐकारादेशः क्रीणा वहै। आडुत्तमस्य पिच्च इति आट् आगमः क्रीणा आवहै। अकसवर्णेदीपः इति क्रीणा वहै। अट्टुप्वाङ्गमिवाये अपि इति नत्वं क्रीणा वहै। सम्यक् क्रीणामः इति समानं भगिनि धन्यवादः सम्यक् सो एतत् स्मर्तव्यं प्रायः पूर्वमुक्तं वा न स्मरामि सो व एंड म सर्वदा समानं भवति सो देयर इज नो डिफरेंस यथा सुप्रत्ययेषु we have bhyam bhis इत्यादि समान प्रत्ययाः अत्र यत् व म वस् मस् एतयोः कार्यं समानम् एवमेव वहि महि एतयोः कार्यम् अपि समानं भवति सन्धिः वा अङ्गकार्यं वा तत्र भेदः न भवति okay so there will be no difference whatever is there for va also for ma similarly for vahi and mahi so the mip may vary right? so atra navamagane kim kim angakaryam apit ajadi pratyayah chet shnabhyasthayor atah apit chedeva pitsu na bhavati pitsu pratyayeshu akassavarne दीर्घः इत्यनेन सवर्ण दीर्घः अपित्सु हलादि प्रत्ययेषु ईहल्यघोः इत्यनेन ईत्वं सो क्रीणातु क्रीणीतात् क्रीणीः क्रीणीतात् सर्वत्र ईत्वं क्रीणा ऐ इत्यत्र वृद्धिरेचि इत्यनेन वृद्धिः सो द्वितीयगणः अदधातुः हनधातुः पर्वतवर्धिनी भगिनी नमस्ते भगिनी श्रूयते खलु श्रूयते प्रत्ययं सिद्धं कृत्वा केवलं प्रत्ययं स्वीकृत्य केवलं कथं योजनं अद् भक्षणे इति तत्र शप् प्रत्ययस्य अधिप्रभृतिभ्यः शपः इति इत्यनेन शपोलुकि भवति अनन्तरम् अत् प्लस् ति अत्र खरिचा इति दकारस्य तकारः आदेशः भवति अत् प्लस् अद् अत् भवति अनन्तरम् अत् प्लस् तिकारः इकारः उकारः एरुः इत्यनेन उत्तमम् अतः अत्तु इति एकं रूपं प्रथमपुरुष एकवचनं तत्र लेखनसमये आदौ एरुः अनन्तरं खरिच खरिच इति अन्ते एव भवति यतोहि अष्टमाध्याये चतुर्थपादे अस्ति त्रिपादिकार्यं विशिष्य अन्ते अस्ति आदौ प्रत्ययपरिवर्तनम् अनन्तरं खरिच अहं प्रथमं कृतवती इदानीम् इतः परं सम्यक् अनन्तरं द्वितीयं रूपम् अस्ति अत्तात् तत्र अद् अनन्तरं तु एरुः इति तु इत्यस्य तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इति सूत्रेण तातङ्गादेशः भवति अद् प्लस् तातङ् तात् अत्तात् पुनः दकारस्य खरिचा इति तकारः भवति अतः अत्तात् इति रूपम् अनन्तरम् अत्तु अत्तात् प्रथमपुरुष एकवचनम् अनन्तरं प्रथमपुरुष द्विवचनम् अत्ताम् इति रूपम् अत्र अद् तस् अत्रापि लोटो लङ्वत् इत्यनेन लङ्वत् भावे
तस्थस्थमिपां तातं तामः इत्यनेन तसः स्थाने ताम् आदेशः। अतः अत् प्लस् ताम् अनन्तरं पुनः दकारस्य खरिचा इति सूत्रेण दकारस्य तकारः। अतः अत् प्लस् ताम् अत्ताम् इति। अत्रापि खरिचा समीचीनमेव अस्ति खलु भगिनि? अन्ते खरिचा आगच्छति। अस्तु। अनन्तरं प्रथमपुरुष बहुवचनस्य अदन्तु इति। अत्र अद् प्लस् जि, अत्र जोन्तः इति अन्तादेशे अद् अन्ति अन्ति एरुः इत्यनेन इकारस्य उत्वाहः भवति अदन्तु इति रूपम् बहुवचनस्य। हरि ओम्। आमां वदतु सम्यक् तावदेव अदन्तु। मध्यमपुरुष एकवचनस्य अद्धि अत्तात् पुनः रूपद्वयम्। अद्धि इत्यस्य अद् प्लस् सि, अत्र अधिप्रभृतिभ्यः शपः इति शपस्य लुक् भवति। अनन्तरं सेर्ह्य पिच्चा इति सेः हि आदेशः। अतः अद् हि। अनन्तरं हुजल्भ्यो हेर्धिः इति हेः धि आदेशः। अतः अद् प्लस् धि अद्धि। अत्तात् इत्यत्र समानमेव हि इति तातङ् भवति। तुह्योस्तातङ् शिष्यन्यतरस्याम् इति तात् इति अत् पुनः खरिचा इति। अतः अत्तात् इति। अत् प्लस् तात् अत्तात्। सो अद्धि अत्तात्। अग्रे तदेव हन धातुं प्रति गच्छामः वा? समानं सम्यगेव, किन्तु विशेषः कोऽपि नास्ति अद् धातौ। यत्र यत्र तकारः अस्ति तत्र खरिच, अन्यत्र अदानि अदाव अदाम समानमेव। हन धातुः। हन धातुः अत्रापि प्रथमपुरुष एकवचनस्य हन्तु किमपि नास्ति, तत्र एरुः इति एव अस्ति केवलम्। अधिप्रभृतिभ्यः नश्चापदान्तस्य झलि अनुस्वारस्य यै परसवर्णः। सो हन् तु तत्र नश्चापदान्तस्य झलि इत्यनेन नकारस्य अनुस्वारः, अनुस्वारस्य यै परसवर्णः। कुत्र आगच्छति भगिनि तत्? हन्तु। तत्र हन्ति इत्यत्र अस्माभिः कृतं। हन् तु नश्चापदान्तस्य झलि इत्यनेन। अत्र प्रथम तिप्रत्ययस्य तिकारस्य अनन्तरं उकारः एरुः इति न आगच्छति वा? आगच्छति तत्तु अस्ति। एरुः इति कृते हन् तु तत्र नकारस्य अनुस्वारादेशः हम् तु, अनन्तरम् अनुस्वारस्य यै परसवर्णः, पुनः हन्तु इत्येव। तत्र भेदः न ज्ञायते, किन्तु तत्र अस्ति इत्यतः आदौ हम् अनुस्वारः, ततः पुनः अनुस्वारस्य परसवर्णे तवर्गस्य पञ्चमः एव भवति, अतः हन्तु। अनन्तरं हन् तात् कृतवती एव, विस्मृतवती इति द्विवचनमेव कृतवती। कृतवती तात् इत्यत्र पुनः तुह्योस्तातङ्ग शिष्यन्यतरस्याम् इत्यनेन तातङ्ग आदेशः। अनन्तरं हन् इत्यस्य अनुदात्तोपदेशः वनति तनोत्यदि इत्यादीना मनुनासिकलोपो जलिङ् इति सूत्रेण नकारस्य लोपः। अतः हतात् इति
हतात् रूपं सो हन् हतात् तात् इति अनुदात्तोपदेश तन्वनति तनोत्यादीनाम् अनुनासिकलोपः झलिकिङ् इति इत्यनेन नकारस्य लोपे नकारस्य हतात् लोपः हतात् इति द्वितीयरूपं प्रथमपुरुष एकवचनस्य हन्तु हतात् इति द्विवचन प्रथमपुरुष द्विवचनस्य हताम् इति रूपं तस्य तस् प्रत्ययस्य लोटो लङ्वत् इति लङ्वत् भावे तस्तस्तमिपां तां तं तामः इति ताम् आदेशः अनन्तरं सार्वधातुकमपि इत्यनेन ङित्वत् भावे अनुदात्तोपदेशे वनति तनोत्यादीनाम् अनुनासिकलोपो झलिङ् इति नकारस्य लोपः हताम् इति रूपम् अनन्तरं प्रथमपुरुष बहुवचनं घ्नन्तु इति प्रथमपुरुष घ्नन्तु अत्र हन् प्लस् झि अत्र सार्वधातुकमपि इत्यनेन ङिद्वद्भावेन घमहन जन खनघसां लोपः नित्यनङि इत्यनेन उपधा अकार लोपः अनन्तरं हन् प्लस् अन्ति इति भवति रूपं हन् प्लस् अन्ति अकारस्य लोपः कृतः पूर्वं तत् पूर्वं जोन्तः इति जकारस्य अन्तादेशः भवति तदनन्तरम् एतत् सार्वधातुकमपि द्वित्वद्भावे अनन्तरम् उपधा लोपः अतः ग न प्लस् अन्ति हकारस्य ह न प्लस् अन्ति अनन्तरं होहन्ते निनेषु इति हस्य कुत्वे घकारः भवति हकारस्य स्थाने अतः घ न प्लस् अन्ति अनन्तरं येरुः इत्यनेन अन्तु संयोगं कृत्वा घ्नन्तु सम्यक् अनन्तरं मध्यमपुरुष द्विवचनस्य जहि जहि इति रूपम् अत्र सिप् प्रत्ययस्य हन् प्लस् सि भवति तत्र सेर्ह पिच इति सेः हि आदेशः हन् प्लस् हि अनन्तरं हन्तेर्जः इति सूत्रेण जकारादेशः हन् स्थाने अतः जहि इति रूपम् सम्यक् एकं क्षणम् इदं सूत्रम् एकमेव नूतनमस्ति लोट्लकारे हन्तेः झः सो बहु सरलमेव हौ परे हि इत्यस्मिन् परे हन् धातोः अङ्गस्य सो हन् इत्यस्य स्थाने ज इति आदेशः भवति अनेकाल्त्वात् सर्वादेशः सो हन् इस् फुल्ली रीप्लेस्ड् बै ज सो हन्तेः जः इति हौ इति अनुवर्तते सो हन्तेः अङ्गस्य हौ हि इत्यस्मिन् परे ज आदेशः एकमेव उदाहरणम् अन्यत् किमपि न भवति सो व्हेन् यु हाव् हन् हि हन् धातोः स्थाने ज इति आदेशः भवति अतः जहि इति रूपम् हन् धातोः लोट्लकारे मध्यमपुरुषे विशिष्टं रूपं यतोहि हन् इति न श्रूयते एव जहि हननं कुरु इत्यर्थः शरैनं जहि रावणिम् इति वाल्मीकिरामायणे प्रसिद्धमस्ति लक्ष्मणः इन्द्रजितः वधार्थम् एकं श्लोकं वदति धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि युद्धे चाप्यप्रतिद्वन्द्वः शरैनं जहि रावणिं हे शर एनं रावणिं रावणस्य अपत्यं पुमान् रावणिः तं जहि सो तं मारय इत्युक्त्वा लक्ष्मणः बाणप्रयोगं करोति तेनैव इन्द्रजितः वधः भवति इति अतः जहि इति प्रयोगः तत्र श्रूयते अग्रे अनन्तरं द्वितीयं रूपं हतात् इति भवति तत्र पुनः
तातङ्ग् इति तात् आदेशः तत्र अनुदात्तोपदेश वनति तनोत्यादीना मनुनासिकलोपो झलिङ् लिखिति इत्यत्र हकारः नकारस्य लोपः हतात् इति भवति। अनन्तरं मध्यमपुरुष द्विवचनं हतम् इति रूपम् अत्र थस् प्रत्ययस्य लोटो लङ्वत् इत्यनेन लङ्वत् भावे तस्तस्तमीपां तां तां तामः इति तम् आदेशः हन् तम्। अनन्तरं सार्वधातुकम् अपित् इत्यनेन निद्वद् भावे पुनः अनुदात्तोपदेश वनति तनोत्यादीना मनुनासिकलोपो झलिङ् इति सूत्रेण नकारस्य लोपः हतम् इति रूपम्। हतम् इति वा द्विवचनं हतम् इति रूपम्। अनन्तरं बहुवचनं हत इति अत्र भगिनी समानमेव समानमेव अतः हत इति केवलम्। अनन्तरं उत्तमपुरुष एकवचनं हनानि तत्र हन् मी तत्र मेर्निः इति सूत्रेण मकारस्य नकारः मी इति नीकार नी भवति हन् प्लस् नि। अनन्तरम् आडुत्तमस्य पिच्च इति आट् आदेशः हन् आ नि अनन्तरं हनानि इति रूपम्। सम्यक्। हनाव इत्यत्रापि आडुत्तमस्य पिच्च इति आट् आदेशः। अनन्तरं लोटो लङ्वत् इत्यनेन लङ्वत् भावे नित्यङ्गितः इति सकारलोपः वस् प्रत्ययस्य अतः हनाव इति रूपम्। सम्यक्। एवं हनाम हनाम अपि समानं। सम्यक्, धन्यवादाः। सो हन्तु हतात् हतां घनन्तु। सो अपित्सु प्रत्ययेषु अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिकलोपः इत्यनेन नकारस्य लोपः। सो हतात् हतां हतं हत। अपित्सु अजादौ प्रत्यये गमहनजनखनघसां लोपः इत्यनेन उपधायाः अकारस्य लोपः। ततश्च होहन्तेर्निन्नेषु इति हकारस्य कुत्वे घ्नन्तु। हि इत्यत्र विशिष्य हन्तेर्जः इति सूत्रं स्मर्तव्यम्। जहि हतात् हतं हत हनानि हनाव हनाम। अन्तिमः सप्तमगणः। अत्र किमपि नास्ति, कुत्र किम् अङ्गम् इति श्रीरञ्जिनी भगिनी वा? अस्तु भगिनि। प्रत्ययः मास्तु भगिनि, प्रत्ययम् अत्र यदस्ति तत् स्वीकृत्य अङ्गकार्यं केवलं वदतु। अस्तु भगिनि। पित् प्रत्ययेषु रुणध् इति अङ्गम्, अपित्सु रुन्ध् इति रूपम्। तिपि परे रुणध् प्लस् धु दशस्ततो धोर्धः इत्यनेन रुणधु इति एकं रूपम्। झरोझरि सवर्णे इत्यनेन रुणधु इति रूपम्। झरोझरि सवर्णे न भवति अत्र। रुणध् तु इत्यस्ति, तत्र रुणध् थु झरो झषस्तथोर्धः इत्यनेन रुणध् धु। ततः झलां झषि इत्यनेन अस्य धकारस्य दकारः, अतः रुणद्धु इति भवति। अत्र झरोझरि सवर्णे इति न भवति। किमर्थं न भवति? हलः परस्य झरः वा लोपः सवर्णे झरि इति झरोझरि सवर्णे। किं किं भवेत् तत्र? हल् वर्णः, एकः हल् वर्णः, हल् वर्णानन्तरं झर् वर्णः, तदनन्तरं पुनः सवर्णः झर्। सो झरोझरि सवर्णे इत्यस्य कार्यार्थं त्रयः हलः अपेक्ष्यन्ते। सो अत्र यत्र अल्लोपः नास्ति रुणध् इति, तत्र अकारः अस्ति अदृध्। अतः रुणध् इति यत्र अस्ति तत्र झरोझरि सवर्णे न भवति। रुन्ध् इति यत्र अस्ति तत्र नकारः अस्ति। सो नकारः हल्, अनन्तरं दकारः,
अनन्तरं धकारः। धकारः अस्तु So, अस्तु अत्र दकारस्य लोपः भवितुम् अर्हति, अग्रे अस्तु अस्तु तदेव धकारः अस्ति चेत्। अतः ऋणद्धु इति एकमेव रूपम्। एकमेव अस्तु अस्तु अग्रे तस् प्रत्यये परे रुन्ध प्लस् धाम् झषस्तथोर्दोर्धः इत्यनेन रुन्धां जलां जषि जश् जषि इत्यनेन अत्र रुन्धां जरोजरि सवर्णे भवति। सम्यक्। अत्र रूपद्वयं रुन्ध धां रुन्धाम्। एवमेव अत्रापि तात् प्रत्यये अपि रुन्धात् रुन्धात् इति रूपद्वयम्। अस्तु जी परे रुन्ध प्लस् अन्तु रुन्धन्तु। सिपि अपित्वात् रुन्धु इति अङ्गं रुन्ध प्लस् धी रुन्ध प्लस् हि अत्र रुन्ध प्लस् धी हुजल्भ्यो हेर्दिः इत्यनेन रुन्ध प्लस् धी रुन्धि रुन्धि जलां जश् जषि इत्यनेन अनन्तरं रूपं झरोजरि सवर्णे इत्यनेन रुन्धि। तस् प्रत्यये परे जषस्तथोर्दोर्धः इत्यनेन रुन्ध प्लस् धम् रुन्धं जलां जश् जषि इत्यनेन झरोजरि सवर्णे रुन्धम्। त प्रत्यये परे जषस्तथोर्दोर्धः इत्यनेन रुन्ध प्लस् ध रुन्ध जलां जश् जषि इत्यनेन झरोजरि सवर्णे इत्यनेन रुन्ध। मिप् प्रत्यये परे रुन्ध प्लस् आनि ऋणध अत्र पित् प्रत्ययः ऋणध प्लस् आनि ऋणधानि तदेव ऋणध प्लस् आव ऋणधाव ऋणध प्लस् आम ऋणधाम। सम्यक्। आत्मनेपदे रुन्ध प्लस् दां रुन्धां जलां जश् जषि इत्यनेन अत्र झरोजरि सवर्णे इत्यनेन रुन्धाम् द्वयं रूपं द्वौ रूपौ भवति। आतां परे रुन्ध प्लस् आतां रुन्धातां जी परे रुन्ध प्लस् अतां रुन्धताम्। थास् प्रत्यये परे रुन्ध प्लस् स्व रुन्स्व खरीच इत्यनेन सम्यक्। रुन्ध प्लस् आतां रुन्धातां रुन्ध प्लस् द्वं रुन्ध अत्र द्वौ रूपौ भवतः रुन्ध्वं झरोजरि सवर्णे इत्यनेन रुन्ध्वम्। द्वे रूपे भवतः। द्वे रूपे भवतः अस्तु। उत्तमपुरुषे पित् प्रत्ययः अतः ऋणध प्लस् ऐ ऋणधै ऋणध प्लस् आवहै ऋणधावहै ऋणध प्लस् आमहै ऋणधामहै। सम्यक् सम्यक् कृतं। सो अत्र उभयं द्रष्टव्यम् इत्युक्ते अपित् प्रत्ययः अस्ति चेत् सो वेर् द टेक्स्ट् इस् इन् मेरून् तत्र रुन्ध इति अङ्गं भवति, यतोहि श्नसोर् अल्लोपः इत्यनेन अल्लोपः भवति। यत्र तु पित् प्रत्ययः ग्रीन् टेक्स्ट् तत्र ऋणध इत्येव अङ्गं, सो तत् स्वीकृत्य कर्तव्यं। सो रुन्ध्व इत्यत्र खरिच इति चर्त्वम्, अन्यत्र सर्वत्र झषस्तथोर्धोधः इति तकारस्य धकारः, झलां जश् झषि इति पूर्वधकारस्य दकारः, यत्र सम्भवः तत्र झरोझरि सवर्णे इत्यनेन लोपः। So सर्वदा स्मर्तव्यं झरोझरि सवर्णे needs 3 consonants together. Okay, so there should be the n, the d and the dh. So atra rundhatam ityatra na bhavati because there is only na and dh. There is no second dakara. Ataha na bhavati. Atra runadhu ityatrapi na bhavati. Tatra kevalam dakaraha dhakaraha asti, nakaraha nasti. So only when all 3 come together we can apply झरोझरि सवर्णे. Okay. अतः कुत्र रूपद्वयम् इति ज्ञातुं तत् स्मर्तव्यम्। हा, भिदधातुः। भिदधातुः अत्रापि द्वौ अङ्गौ भवतः भिनद् पिति प्रत्यये भिन्द् अपिति। भिन्द् प्लस् तु भिनद् प्लस् तु भिनत्तु करिच इत्यनेन भिन्द् प्लस् ताम्
भिन्तां करिच इत्यनेन झरोजरि सवर्णे इत्यनेन भिन्ताम् भिन्द् प्लस् अन्तु भिन्दन्तु तात् अहं तात् विस्मृतवती बिन्द् प्लस् तात् बिन्द् प्लस् तात् भिन्तात् अथवा भिन्तात् तत्र करिच इत्यनेन भिन्तात् झरोजरि सवर्णे इत्यनेन भिन्तात् सिप् प्रत्यये परे बिन्द् प्लस् धि हुजल्भ्यो हेर्धिः इत्यनेन धि भिन्दी भिन्दी इति एकं रूपं झरोजरि सवर्णे इत्यनेन भिन्दी भिन्द् प्लस् तस् प्रत्यये परे भिन्तम् इति करिच इत्यनेन एकं रूपं भिन्तम् इति झरोजरि सवर्णे अनन्तरं रूपम् भिन्द् प्लस् तत्र भिन्थ इति करिच इत्यनेन एकं रूपं भिन्त इति झरोजरि सवर्णे अनन्तरं रूपम् उत्तमपुरुषे पित् प्रत्ययः अथवा भिनद् प्लस् आनि भिनदानि भिनद् प्लस् वस् भिनद् प्लस् वस् भिनदाव भिनद् प्लस् आम भिनदाम आत्मनेपदे बिन्द् प्लस् तं तत्र भिन्तां करिच इत्यनेन झरोजरि सवर्णे भिन्ताम् बिन्द् प्लस् आतां भिन्दातां बिन्द् प्लस् ज भिन्दतां बिन्द् प्लस् तास् प्रत्यये परे बिन्द् प्लस् स्व भिन्द् स्व करिच इत्यनेन भिन्द् प्लस् आतां भिन्दातां भिन्द् प्लस् द्वम् अत्र भिन्द्वम् इति एकं रूपं झरोजरि सवर्णे भिन्द्वम् अनन्तरं रूपं केवलं झरोजरि सवर्णे यतोहि तत्र भिन्द् इति अस्ति इट् इस् रेडी सो न दध झरोजरि सवर्णे इति रूपे भिन्ध्वम् इति रूपम् अस्तु उत्तमपुरुषे भिनद् प्लस् ऐ भिनदै भिनद् प्लस् आवहै भिनदावहै भिनद् प्लस् आमहै भिनदामहै सम्यक् तत्र झरोजरि सवर्णे भिन्धि भिन्ध्वम् इत्यत्र केवलं झरोजरि सवर्णे तकारः अस्ति चेत् खरिच अनन्तरं झरोजरि सवर्णे इति भवति सम्यक् सो लोट्लकारस्य सुष्ठु अभ्यासः सर्वैः कृतः इति मन्ये सो अद्यतन अभ्यासः सो फॉर दोस् हू हैव नॉट वर्क्ड आउट द अदर गणास् सर्वेषां गणानाम् अभ्यासः कर्तव्यः अतः कानिचन पदानि सन्ति अभ्यासं कुर्वन्तु केऽपि प्रश्नाः सन्ति वा लोट्लकारे आं भगिनी प्रष्टुं शक्नोमि वा आम् आं पृच्छतु बहु बेसिक् क्वश्चन् भगिनी चिन्ता नास्ति मम कन्फ्यूजन् जातम् इदानीं पित् प्रत्ययाः इत्युक्ते केवलं मिप् सिप् तिप् मिप् सिप् इति किल तत्र आव आम इत्यत्रापि पित् इति स्वीकृतं आडुत्तमस्य पित् च यदा आडागमः क्रियते तदा प्रत्ययः पित् भवति अत एव परस्मैपदे आत्मनेपदे उभयत्रापि सर्वे प्रत्ययाः उत्तमपुरुषप्रत्ययाः पितः भवन्ति आगमः प्रत्ययस्य विहितः सो तत् पित्वं प्रत्ययस्यापि भवति अस्तु अस्तु भगिनी चिन्ता नास्ति बहुभिः अयं प्रश्नः पृष्टः भवती अत्र पृच्छति अन्यैः सन्देशद्वारा पृष्टम् अतः चिन्ता मास्तु तद् भवत्येव तत्र आडुत्तमस्य पिच्च इत्यत्र तत्र पित् विधानं तदर्थमेव क्रियते अस्तु अग्रे गच्छामः त्रयः सार्वधातुकलकाराः अस्माभिः अधीताः लट् लकारः लङ् लकारः एवं लोट् लकारः अन्तिमः सार्वधातुकलकारः अस्ति विधिलिङ् लकारः अद्य आरम्भं कुर्मः लकारविधानं तत्र विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् इति सूत्रम् एतदग्रे एव लोट् च इत्यनेन लोट् लकारः अपि एतेषु अर्थेषु एव भवति विधि निमन्त्रण आमन्त्रण अधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् इत्युच्यते
तत्र सिद्धान्तकौमुद्यां प्रत्येकं कः अर्थः इत्यपि दीयते। विधिः प्रेरणं भृत्यादेः निकृष्टस्य प्रवर्तनम्। So vidhi is an absolute order. यत्र तस्य निराकरणं कर्तुम् अशक्यं तस्मै यत् उच्यते प्रेरणं। वस्तुतः अग्रे अन्ते सः वदति प्रवर्तनायां लिङ् इत्येव सुवचम्। वस्तुतः कः अर्थः लिङ्लकारस्य? प्रवर्तना। प्रवर्तना इत्युक्ते अन्यं कार्यकरणे वयं प्रवर्तयामः। कुर्यात् इत्युक्ते वयं न कुर्मः, अन्यं कर्तुं प्रेरयामः, तदेव प्रवर्तना इत्युच्यते। सा च प्रवर्तना बहुधा भवितुम् अर्हति। So there are gradations in which you ask somebody to do. So द्वयं तु समानं। सामान्यतः लोट्लकारस्य विधिलिङ्लकारस्य वा आङ्ग्लभाषया अर्थः दीयते चेत् order or request ityuchyate. So you either tell them with authority so that they have to do it, or you request them so that they oblige. Tatra tu dvayameva asti, kintu shastre pashyantu, it is not just two things. So there is a series of gradations in between that absolute order and request. So vidhihi iti tu tat किं प्रेरणं भृत्यादेः निकृष्टस्य प्रवर्तनम्। यः निकृष्टः इत्युक्ते अस्मदपेक्षया न्यून अधिकारे यः अस्ति, यथा कश्चित् भृत्यः, तस्य प्रवर्तनं तं यदि वदामः क्रीणीः इति, तर्हि तेन क्रेतव्यमेव। तत्र ऑप्शन अन्यत् किमपि नास्ति, तत् विधिः। अग्रिममस्ति निमन्त्रणम्। निमन्त्रणं नियोगकरणम् आवश्यके श्राद्धभोजनादौ दौहित्रादेः प्रवर्तनम्। So nimantranam is not like an order to a junior person. It is an invitation. It is actually an invitation, but the recipient cannot reject it. So avashyake shraddha bhojanadau dauhitradehe pravartanam. Shraddha bhojanam bhavati, tatra vishishya shraddha bhojane dauhitrasya putryaha putraha dauhitraha तस्य मुख्यत्वं भवति श्राद्धे, तेन तत्र भोक्तव्यम् इति। तदर्थं यदि आह्वानं दीयते तत्तु आह्वानम्। इदानीं विवाहे कोऽपि आह्वयति चेत् गन्तुं यदि शक्यते गच्छामः, नो चेत् न गच्छामः, तत्र ऑप्शन अस्ति। किन्तु दौहित्रः यदि श्राद्धार्थम् आहूयते तत्र निराकर्तुं तस्य अधिकारः नास्ति। अतः आवश्यके श्राद्धभोजनादौ अवश्यं कर्तव्यं यदस्ति तत्र निमन्त्रणम् इत्युच्यते। सो निमन्त्रणं नियोगकरणम् आवश्यके श्राद्धभोजनादौ दौहित्रादेः प्रवर्तनम्। सो तत्र श्वः श्राद्धमस्ति आगच्छेः इति उच्यते चेत् तत् निमन्त्रणम्। आमन्त्रणं कामचारानुज्ञा। सो द सेम इन्वैट, but if it is left to your wish, so you can go, you cannot, no, that is depending on your desire, tat amantranam. So invite, yatha vivahadishu amantranam diyate. Adhishtaha, adhishtaha satkara purvakaha vyaparaha. So adhishta is a satkara purvaka vyapara. यथा कश्चित् गुरुः गृहम् आगच्छति अथवा ज्येष्ठाः गृहम् आगच्छन्ति, तत्र वयम् उपविशतु अथवा उपविशेत् इति वदामः. It is not an order to the guru, it is not an invite, it is a satkara purvakah vyaparah. Tatra upavishatu ityukte tatra there is a this one. So it is not like a request, you are not asking them to do something for you, it is something which is told with respect. So respectful, this thing making somebody else do with a respectful tone is called adhishta. Anyadvayam tatra na dattam kaumudyam samprashnaha. Samprashnaha ityukte aham vyakaranam adhiya uta tarkam. So should I study vyakarana or should I study tarka? So samprashnaha. So asking with an option. So you are asking somebody for guidance regarding an option. That is called samprashna.
and there is prarthana. Prarthana is request. We know what is prarthana. Evam eteshu sarveshu artheshu linglakaraha bhavati iti sutrakareణ uchyate. Vidhi nimantrana mantranadhishta samprashna prarthaneshu ling. Abhishta na adhishta ityeva. तत्र बहूनां भ्रमः भवति. अभीष्टम् इत्युक्ते इच्छा इत्यर्थः. तत्र अस्य सम्बन्धः नास्ति. अधीष्ट इति धकारः तत्र. अतः प्रवर्तनायां लिङ् इत्येव सुवचम्. एतत् सर्वं सूत्रकारेण स्पष्टप्रतिपत्त्यर्थम् उक्तमस्ति. येन केनापि प्रकारेण प्रवर्तना अन्यस्य क्रियायां प्रवर्तनं भवति. तत् अन्यस्य आत्मनः वा कदाचित् अहं कुर्याम् इत्यपि भवति. तत्र तादृशी प्रवर्तना लिङ्लकारेण बोध्यते. चतुर्णां पृथगुपादानं प्रपञ्चार्थम्. तत्रापि विशिष्य विधि निमन्त्रण आमन्त्रण अधीष्ट all these can be clubbed into one is what he is saying. पृथक् उपादानं प्रपञ्चार्थम् स्पष्ट प्रतिपत्त्यर्थमेव पृथक् पृथक् उच्यते इति अनेन सूत्रेण विधिलिङ् लकारः विधीयते. वस्तुतः लकारः लिङ् इत्येव विद्यादिषु अर्थेषु विधीयते इत्यतः अस्माभिः विधिलिङ् इत्युच्यते. विधिलिङ् लकार सम्बद्ध. Soumya Bhagini, is vidiling and lot exactly the same, or where does it differ? No, in the common meanings it does not differ. Okay, there are some extra meanings, like say if we look at the lakarartha prakarana, so there are many additional meanings in which sometimes ling is given and lot is given. So some of those there may be some differences, but in this aspect there is no difference, because he just says lot cha, lot api eshu artheshu eva bhavati. Atah bhedah nasti. Dhanyavada. So ladhikaram pashyamah chet lingaha iti atra arabhyate. So we saw the lot, then there is a whole series of lot. After that he starts with the common karyas for nit lakaras. Nityam nitaha itascha tasthasthamipam tam tam tamah iti sarveshu nitsu lakareshu samanam bhavati. Tadanantaram vishishya ling lakarasya from 102 to 108 etat sarvam api kevalam ling lakare bhavati. So lingaha siyut yasut parasmai padeshu udatto ngicca kidashishi jhasyaran ito at sut tithoho jher jus. Atra smartavyam atra sarvatrapi lingaha ityeva asti. Ityukte vidhiling ashirling ubhayatrapi bhavati. The only sutra which distinguishes is this kid ashishi. Ashishi yaha ling saha ashishi ling tasya yasudagamaha kit bhavati. The general yasutagama is nit. He is giving kit for a specific reason. Kitvasya vishishtam prayojanam asti. Kintu tadvihaya atra pratyaya nirmane yani sutrani dattani tatra bhedah nasti. एतानि सूत्राणि यथा विधिलिङ् लकारे तथा आशीर्लिङ् लकारे अपि प्रवर्तन्ते, किन्तु प्रत्ययभेदः भवति. कथं भवति इति अग्रे पश्यामः. आदौ अद्य एतेषां सूत्राणां केवलम् अर्थं जानीमः. कथं तेषां प्रत्ययनिर्माणे उपयोगः इति अग्रिमवर्गे पश्यामः. सो लिङः सियुट् इति प्रथमं सूत्रं. ततः पूर्वं एतानि त्रीणि सूत्राणि नित्यं ङितः इतश्च तस्थस्थमिपां तां तं तामः सामान्यतः ङितः लस्य ङित् लकारस्यैव विहिताः. अतः लिङ् लकारे अपि एतेषां त्रयाणां सूत्राणां प्रवृत्तिः भवति. So just like lang, these three sutras can also be applied to ling because they are given in general for a ङित् lakara, not for specifically lang. Agre, so from 99 itself we start with the sutras, applying sutras for ling. So agrimam asti lingaha siyut. Paniniya vyakarane yatra yatra ante t k m tit kit mit bhavati tatra saha agamaha iti jnayate. So lingaha siyut, ling lakara pratyayanam siyut iti agamaha bhavati.
So siyut is an agama. Sarveshu agameshu ukaraha uchcharanarthaha. So takaraha itsamyakaha ukaraha uchcharanarthaha siy iti vastutaha agamaha. Sakaraha ikaraha yakaraha etesham samudayah agamatvena vidhiyate. Saha कीदृशः आगमः टित् आगमः आद्यन्तौ टकितौ इत्यनेन आद्यवयवः भवति. सो प्रत्ययस्य आदौ सीय इति योज्यते लिङ्लकार प्रत्ययानाम्. अत्र वस्तुतः सामान्यतः अयम् आगमः विधीयते सर्वेषां प्रत्ययानां सीयुट् आगमः भवति. किन्तु अग्रिमं सूत्रं पश्यामः चेत् यासुट् परस्मैपदेषु इत्यनेन यासुट् आगमः विधीयते परस्मैपदेषु. Right? So सामान्यतः सीयुट् इति आगमः अस्ति. परस्मैपदेषु यासुट् आगमः विधीयते इत्यतः आत्मनेपदे सीयुट् परस्मैपदे यासुट् इति व्यवस्था. So this is very similar to parasmaipada and atmanepada. Tatra laha parasmaipadam ityanena samanyatah ladeshanam parasmaipada samnya vihita. Tadanantaram tanganau atmanepadam ityanena tang ana etayoho atmanepada samnya vihita. Ataha shishtasya tiptasjhi sipthastha mibvasmas etesham parasmaipadam iti jnayate. So अत्रापि सामान्यतः लिङ्लकारस्य सीयुट् आगमः विहितः. किन्तु अग्रे परस्मैपदानां यासुट् इति आगमः विहितः. अतः आत्मनेपद प्रत्ययानां सीयुट् इति आगमः भवति परस्मैपद प्रत्ययानां. सो परस्मैपदानां लिङ्लकार प्रत्ययानां यासुट् इति आगमः भवति. यासुट् इत्यत्रापि टकारः इत्संज्ञकः सु इत्यत्र उकारः उच्चारणार्थः यास् इति आगमः. सीयुट् इत्यत्र सीय इति आगमः. यासुट् इत्यत्र यास् इति आगमः. अयमपि टित् आगमः. अतः आद्यवयवः भवति आद्यन्तौ टकितौ इति. अपि च अत्र उच्यते उदात्तः ङित् च ङित् भवति. अयं यासुट् आगमः ङित् भवति. So the moment it is ङित्, there is guna nishedha. Right? So यासुट् परस्मैपदे यासुट् आगमे कृते तत्र guna nishedha bhavati इति ज्ञातव्यं. तत्र ङित्वम् अस्ति. Okay. Excuse me just for one moment. अग्रे पश्यामः. अग्रिमं सूत्रमस्ति किदाशिषि. यासुट् परस्मैपदेषु उदात्तः ङित् च इति उक्तम्. आशिषि कित् भवति. सो आशीर्लिङ् आशीरर्थे यः लिङ्लकारः तत्र उदात्तः कित् यासुट् आगमः भवति. We add the same यासुट् in आशीर्लिङ् किन्तु सः कित् भवति. तत्र ङित् कित् एतयोः लघु भेदः अस्ति. कानिचन कार्याणि केवलं ङित्सु प्रत्ययेषु भवन्ति, कानिचन केवलं कित्सु प्रत्ययेषु भवन्ति. अतः प्रायः अस्माभिः अधीयमानेषु धातुषु अयं भेदः ज्ञायते वा न वा, प्रायः न स्यात्. We will see when we come. But in Ashirling we get the same yasut but with the kitva property instead of the ङित्वा property. So agrimam asti झस्य रन्. लिङः इति अनुवर्तते. साक्षात् प्रत्ययस्य आदेशः. झ प्रत्ययस्य रन् इति आदेशः भवति. सो लिङ्लकारे झ आत्मनेपदे प्रथमपुरुष बहुवचन प्रत्ययः. तस्य रन् इति आदेशः भवति. झस्य रन्. इटः अत्. इट् वहि महिङ् इत्यत्र आत्मनेपदे उत्तमपुरुषैकवचने इट् प्रत्ययः. तस्य अत्. अत् इत्युक्ते ह्रस्व अकारः. सो अ आदेशः भवति. लिङ्लकारे इट् प्रत्ययस्य अ इति आदेशः भवति. अपि च अग्रिममस्ति सुट् तिथोः.
So jhasya run and ito at are both adeshas. पुनः अपरः आगमः विधीयते सुट् तिथोः लिङ्लकारे तकार थकारयोः तिथोः तत्र ति इत्यत्र इकारः उच्चारणार्थः केवलं त् थ तकार थकारयोः इत्येव अर्थः सो तकार थकारयोः सुट् इति आगमः भवति सुट् आगमः अपि टित् अस्ति तकारस्य आदौ अथवा थकारस्य आदौ भवति अत्र केवलं सकारः सुट् इत्यत्र उकारः उच्चारणार्थः सकारागमः इत्यर्थः तकार थकारयोः आदौ सकारागमः भवति अन्तिमं सूत्रमस्ति झेः जुस् लिङ्लकारे झि प्रत्ययस्य जुस् इति आदेशः भवति सो संक्षेपेण जानीमः चेत् विधिलिङ् लकारे विशिष्य आदेशाः आगमाः उभये विधीयन्ते एतावत् पर्यन्तं कुत्रापि प्रत्ययस्य आगमः न दृष्टः अत्र उभयम् अस्ति आदेशः कः झस्य रन् सो झ रिप्लेस्ड बाय रन् झेः जुस् झि इत्यस्य जुस् आदेशः सो परस्मैपदे सर्वेभ्यः धातुभ्यः परस्य झि इत्यस्य जुस् देयर आर नो कंडीशंस प्लीज रिमेंबर दीज आर ऑल very general sutras लिङ् लकारे झि इत्यस्य जुस् भवति झ इत्यस्य रन् भवति इट् इत्यस्य अ भवति इटो अत् एते त्रयः आदेशाः विशिष्य विधिलिङ् लकारस्य अनेन सह सामान्यतः ये ङित् लकार आदेशाः तस्थस्थमिपां तां तं तामः नित्यं ङितः इतश्च एते अपि भवन्ति आगमाः अपि त्रयः विधीयन्ते सर्वेषां परस्मैपदप्रत्ययानां यासुट् आगमः भवति सर्वेषाम् आत्मनेपदप्रत्ययानां सीयुट् आगमः भवति यत्र यत्र प्रत्यये तकारः थकारः वा अस्ति परस्मैपदे वा भवतु आत्मनेपदे वा भवतु उभयत्रापि तकार थकारयोः सुट् इति आगमः भवति सो आदेशाः आगमाः उभये स्मर्तव्याः सो अग्रिमवर्गे कथम् एकैकस्य प्रत्ययस्य परिवर्तनं कथं भवति इति पश्यामः सो in the previous cases usually the pratyaya parivartana was easy. Here it is only the pratyaya parivartana. We need to do 4 or 5 steps to arrive at the pratyayas. But once we get the pratyayas, it becomes very easy. Okay? So angakaryam bahu saralam. Kintu pratyaya nirmane etesham sarvesham सूत्राणां उपयोगः भवति आगमः यासुटागमः कर्तव्यः सुडागमः कर्तव्यः ततः लोपः अपि अस्ति लोपः अपि कर्तव्यः okay so pratyaya modification in vidhiling lakara takes place in multiple steps so agrima varge pratyayan pashyamah angakaryam api pashyamah angakaryam bahu saralam vidhiling lakare so with the next class we will be completing the sarvadhatuka lakaras लट् लोट् लङ् विधिलिङ् लकाराः समाप्ताः अग्रिम सप्ताहतः आर्धधातुक लकाराः इतोपि 6 लकाराः सन्ति तेषाम् अध्ययनं करिष्यामः प्रश्नाः केऽपि सन्ति वा Again, I have a question. So in late, I think we said earlier that there is a sarvadhatuka late and ardhadhatuka late also, right? But late, I think you initially said that it is found only in Vedas. So is it because of that that it is not given the book as well and we will see? Yes, yes. Vedeshu eva ateva loke dashalakaraha ityukte lat lit lut lit lot lang vidhiling ashirling lung lring ityeva late lakaraha vede nasti atah samanyatah dashalakaranam परिगणने तत् न भवति केवलं वैदिक प्रक्रियायामेव भवति Okay, thanks. So we don't have to worry about the forms in late. So late lakara is slightly complex also because I mean vedeshu vishishya drishtanu vidhischandasi ityuchyate tatra adagamah iti for each form there are like at least 2-3 options in late
तेषाम् अध्ययनं वैदिकप्रक्रियायामेव क्रियते। लौकिकप्रक्रियायां सिद्धान्तकौमुद्यामपि दशगणी प्रक्रिया इत्यत्र एते एव दशलकाराः, लेट्लकारः नास्ति। अन्ते वैदिकप्रक्रियायामेव लेट्लकाररूपाणि तेषां निष्पत्तिः दीयते। अन्ये केऽपि प्रश्नाः? येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। धन्यवादः।